जय श्री कुल देवता। यह शिव सर्वदोष निवारण स्तोत्र किसी भय या दिखावे के लिए नहीं, बल्कि अपने भीतर जमे दोषों को शांत करने की साधना है। जब जीवन में कारण समझ न आए, कुल, कर्म या ग्रहों का भार मन को दबाने लगे, तब महादेव का स्मरण ही सबसे सुरक्षित शरण होता है। इस स्तोत्र के 11 पाठ श्रद्धा और स्थिर मन से सुने। न कोई जल्दबाजी, न कोई अपेक्षा, केवल शिव के चरणों में स्वयं को सौंपते हुए। तो आइए प्रारंभ करते हैं इस स्तोत्र पाठ को। श्री शिव सर्वदोष निवारण स्तोत्रम्। देवदेवं महादेवं शंभुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्म समुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते तत्सर्वं शमयेशाना शिवशुद्धस्वभावका। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वरा। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायका। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिवा। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदा शिवा। देवदेवं महादेवं शंभुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्म समुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते तत्सर्वं शमयेशाना शिवशुद्धस्वभावका। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वरा। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायका। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिवा। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदा शिवा। देवदेवं महादेवं। शम्भुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्म समुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते तत्सर्वं शमयेशाना शिवशुद्धस्वभावका। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वरा। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायका। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिवा। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदा शिवा। देवदेवं महादेवं शम्भुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्म समुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते तत्सर्वं शमयेशाना शिवशुद्धस्वभावका। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वरा। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायका। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिवा। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदा शिवा। देवदेवं महादेवं शम्भुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्म समुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते। तत्सर्वं शमयेशाना शिवशुद्धस्वभावका। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वर। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायका। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिव। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदा शिवा। देवदेवं महादेवं शम्भुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्मसमुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते तत्सर्वं शमयेशाना शिवशुद्धस्वभावका। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वर। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायका। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिव। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदा शिवा। देवदेवं महादेवं शम्भुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्मसमुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते तत्सर्वं शमयेशाना शिवशुद्धस्वभावका। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वर। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायका। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिव। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदाशिवा। देवदेवं महादेवं शम्भुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्म समुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते तत्सर्वं शमयेशाना शिवशुद्धस्वभावका। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वरा। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायका। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिवा। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदाशिवा। देवदेवं महादेवं शम्भुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्म समुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते तत्सर्वं शमयेशाना शिवशुद्धस्वभावका। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वरा। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायका। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिवा। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदाशिवा। देवदेवं महादेवं शम्भुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्म समुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते तत्सर्वं शमयेशाना शिवशुद्धस्वभावक। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वर। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायक। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिव। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदा शिव। देवदेवं महादेवं शम्भुं शान्तस्वरूपिणं नमामि शिरसा नित्यं सर्वदोषहरं हरम्। अज्ञानजन्यदोषाश्च कृतान् कृतसंज्ञकान् हर त्वं करुणानाथ भक्तानां शरणं प्रभो। कुलकर्मसमुत्थाश्च पितृजं च महाद्युते दोषान् प्रशमयेशाना भक्तवत्सल शङ्करा। ग्रहयोगविकाराश्च कालदोषसमुद्भवान् नाशय त्वं महादेव नमो नीलकण्ठते। मानसं वाचिकं कायं यद्दोषं मम वर्तते तत्सर्वं शमयेशाना शिवशुद्धस्वभावक। भयशोकविषादाश्च क्लेशसन्तापसम्भवान् अपनय प्रभो नित्यं त्र्यम्बक नमोऽस्तु ते। दृष्टादृष्टभयाश्चैव बाधां दृश्यामदृश्यकां शमय त्वं जगन्नाथ शरणं मे भवेश्वर। अहङ्कारकृतान् दोषान् रागद्वेषसमुद्भवान् भस्मीकुरु महेशाना ज्ञानदीपप्रदायक। त्वत्पादस्मरणं नित्यं दोषशान्तिकरं शिव। एतस्मिन्नाश्रिते चित्ते स्थितिं देहि सदा शिव। श्री शिव सर्वदोषनिवारण स्तोत्रं श्री शिवार्पणमस्तु।